सदा वसन्तं विद्यारविन्दे भवं भवानी सहितं नमामि मन्दारमाला कलितालकाये कपालमालाङ्कितसुन्दराय दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय खाली लोकांगण मंदिर चरण डोळ्यान पाहिन रूप तुझे प्रेमे अलिंगिन आनंदी पूजिन भावे ओवाळीन म्हणे नमः त्वमेव माता पिता त्वमेव बंधुच सखा त्वमेव विद्या द्रवणं त्वमेव सर्वं मम देवदेव कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृति स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय इति समर्पयामि अच्युतं केशवं राम नारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिका वल्लभं जानकीनायकं रामचन्द्रं भजे हरे राम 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 हरे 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 कृष्ण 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 हरे हरे